सर्वेभ्यो नमो नमः। भवतां समेषां संस्कृत ईपीजी पाठशालायां स्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याविधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। अधुना पाठे अस्मिन् सिद्धे शब्दार्थसम्बन्धे लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति वार्तिके यः प्रथमः खण्डः वर्तते सिद्धे शब्दार्थसम्बन्धे इति, तत्र सिद्धशब्दस्य नित्यपर्यायवाचकत्वव्यवस्थापनं क्रियते। ततः परं लोकतः इति अपरस्य खण्डस्य व्याख्या च अत्र प्रस्तूयते। तत्र सिद्धशब्दः नित्यपर्यायवाची इत्युक्तम्। यथा सिद्धः द्यौः, सिद्धा पृथ्वी, सिद्धमाकाशम् इत्यादौ सिद्धशब्दः नित्यपर्यायत्वेन प्रयुक्तो वर्तते। अतः वार्तिके प्रयुक्तसिद्धशब्दोऽपि नित्यपर्यायवाची इत्युक्तम्। तत्र आक्षेपः कृतः, यद्यपि तेषु प्रयोगेषु श्रूयमाणः यः सिद्धशब्दः नित्यपर्यायवाची, तथापि अन्येषु अपि स्थलेषु सिद्धशब्दः प्रयुज्यते अनित्यार्थे। कुत्र सिद्धशब्दः कार्येषु अपि वर्तते, अनित्यभूतेषु पदार्थेषु अपि सिद्धशब्दस्य प्रयोगः क्रियते। तद्यथा सिद्धः ओदनः, सिद्धः सूपः, सिद्धा यवागूः इति। एवं च कार्येषु अपि सिद्धशब्दस्य प्रयोगः दृश्यते। अतः पूर्वप्रदर्शित उदाहरण विपरीत उदाहरण प्रदर्शनेन यत्र सिद्धशब्दस्य कार्यार्थकत्वं प्रतीयते, तादृश उदाहरण प्रदर्शनेन वार्तिके यः सिद्धशब्दः वर्तते तस्य नित्यपर्यायवाचकत्वम् अत्र निरस्तम्। अतः वार्तिके प्रयुक्तः सिद्धशब्दः नित्यपर्यायवाची भवितुं नार्हति। यतोहि सिद्धशब्दः यथा नित्यपर्यायत्वेन क्वचित् दृश्यते एवं कार्यपर्यायत्वेनापि क्वचित् दृश्यते। अतः तान् उदाहरणानि आधारीकृत्य सिद्धशब्दः अत्र नित्यपर्यायवाची इति वक्तुं न शक्यते इति आक्षेपस्य आशयः। तदानीं तस्य समाधानं किम् उक्तमत्र भाष्यकृता, संग्रहे व्याडिविरचिते संग्रहनामग्रन्थे सिद्धशब्दः कार्यस्य विपरीतार्थबोधकशब्देन प्रयुक्तो वर्तते। कार्यप्रतिद्वन्द्वितया तत्र प्रयुक्तं वर्तते इदं सिद्धपदं। तत्र हि किं कार्यः शब्दः अतः सिद्धः इति प्रश्नः कृतः। तत्र प्रश्नः अयं वर्तते, तत्र संग्रह नामके ग्रन्थे इत्थं वचनं वर्तते, किं कार्यः शब्दः अथ सिद्धः इति। तर्हि कार्यप्रतिद्वन्द्वितया सिद्धशब्दः तत्र प्रयुक्तः। अतः तत्सम्बन्ध व्याकरणग्रन्थत्वात् अस्यापि अत्र प्रयुक्तः सिद्धशब्दश्च नित्यपर्यायवाची इति निश्चीयते। अथवा अत्र सिद्धशब्दस्य व्यवस्थापनम् अत्र चतुर्भिः समाधानैः कृतं। तत्र सिद्धशब्दः कार्येषु अपि वर्तते, अतः अयं सिद्धशब्दः नित्यपर्यायवाची इत्यत्र प्रमाणं किम् इत्याक्षेपे कृते संग्रहनामकग्रन्थम् आधारीकृत्य सिद्धशब्दस्य नित्यपर्यायवाचित्वं व्यवस्थापितम्। एवमेव इतोपि त्रिभिः प्रमाणैः सिद्धशब्दस्य अत्र नित्यपर्यायवाचित्वं व्यवस्थाप्यते। तदेव भाष्यकारेण उक्तं द्वितीयं प्रमाणमिदम्। अथवा सन्ति एकपदान्यवधारणानि तद्यथा अभक्षः वायुभक्षः इति। अप एव भक्षयति वायुमेव भक्षयति इति गम्यते। एवम् इहापि सिद्ध एव न साध्यः इति। एकपदान्यवधारणानि इत्युक्तम्। एकपदान्यवधारणानि नाम एवकारं विना, एव शब्दप्रयोगं विना यत्र अवधारणार्थः प्रतीयते सामर्थ्यवशात् तद्भवति एकपदान्यवधारणानि इत्युच्यते। यथा अभक्षः इति, सर्वेपि अपः भक्षयन्त्येव। तर्हि सर्वेप्यपः भक्षयन्ति इत्युक्ते तर्हि पुनः अपशब्दप्रयोगः अप एव भक्षयति इति इमम् अर्थं गमयति। तर्हि अत्र सामर्थ्यात् अवधारणार्थः प्रतीयते। तद्वदेव अत्रापि सिद्ध एव न साध्यः इति एवकारं विनापि अत्र अवधारणार्थप्रतीतिः वर्तते। अत्रापि सामर्थ्यात् एवकारं विनैव अवधारणप्रतीतिः। नित्यानित्यव्यतिरेकेन तृतीयस्य भेदस्य अत्र असत्वात्
कस्यचित् वस्तुनः उत्पत्तेः प्राक् तथा प्रध्वंसोत्तरं वा असत्वात् उत्पत्तिस्थित्यवस्थायाम् एव सत्वात् तदानीमेव तस्य सिद्धत्वेन व्यवहारः सम्भवति। एवं च सर्वेषां वस्तूनां सर्वदा सिद्धत्वेन तत्सामर्थ्यात् वार्तिके सिद्धशब्दः अवधारणार्थसहितः अर्थात् सिद्ध एव न साध्यः इति। इत्थं सिद्ध एव न साध्यः इत्यर्थलाभात् सिद्धशब्दस्य नित्यपर्यायत्वम् अत्र सिद्धम्। अतः तृतीयेन प्रकारेण पुनः सिद्धशब्दस्य नित्यपर्यायवाचित्वं व्यवस्थापयति अत्र भाष्यकारः। सिद्धे शब्दार्थसम्बन्धे इत्यत्र सिद्धशब्दे पूर्वपदलोपः द्रष्टव्यः इत्युक्तम्। इदम् अत्र भाष्यवचनं च वर्तते, अथवा पूर्वपदलोपोऽत्र द्रष्टव्यः। अत्यन्तसिद्धः सिद्धः इति तद्यथा देवदत्तः दत्तः सत्यभामा भामा इति। एवं च अत्यन्तसिद्ध एव अत्र सिद्धशब्देन बोध्यते। यथा देवदत्तशब्दैकदेशदत्तशब्देन सः देवदत्तः यथा वा तत्र प्रतीतिविषयो भवति, सत्यभामा इत्यत्र तत्शब्दैकदेशभामाशब्दप्रयोगेनापि सत्यभामायाः प्रतीतिः यथा स्यात् तथा अत्रापि अत्यन्तसिद्धः इत्यर्थे सिद्धशब्दः प्रयुज्यते। अत्यन्तसिद्धः इति शब्दैकदेशः यः सिद्धशब्दः सः प्रयुज्यते। अतः अत्यन्तसिद्धः सिद्धः इत्यर्थः अत्र प्रतीयते। एवं च अनेन तृतीयप्रकारेण सिद्धशब्दस्य नित्यपर्यायवाचित्वं सिद्धम्। अथवा चतुर्थः प्रकारः व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति परिभाषामादाय अत्र सिद्धशब्दः नित्यपर्यायवाची इति व्याख्यास्यते। सन्देहमात्रेण शास्त्रम् अप्रामाणिकं न प्रमाणान्तरेण निश्चयोत्पादात्। एवं च चतुर्भिः प्रकारैः चतुर्भिः समाधानैः सिद्धशब्दस्य नित्यपर्यायवाचित्वं व्यवस्थापितम्। अत्र सिद्धशब्दस्य नित्यपर्यायवाचित्व विघटने आशंकिते सति एवं सिद्धशब्दः नित्यपर्यायवाची इत्यागतम्। पुनः अत्र आशंका कृता, किमर्थं तर्हि एवं संदिग्धस्य शब्दस्य कस्यचित् उच्चारणम्? इदानीं सिद्धशब्दोच्चारणेन अत्र संशयः उत्पन्नः, किमयं सिद्धशब्दः नित्यपर्यायः उत कार्यपरः इति। एवं सति स एव शब्दः उच्चारणीयः यस्मिन् उच्चारिते सति संशय एव न स्यात्। अर्थात् साक्षात् नित्यशब्द एव कुतो न प्रयुज्यते। एवं सति संशयः एव नोत्पन्नः स्यात्, किम् अयं सिद्धशब्दः नित्यपर्यायो वा उत कार्यपर्यायो वा इति। तर्हि नित्यशब्दः एव कुतो न प्रयुक्तः? तस्य समाधानं भाष्यकारेण उक्तं वर्तते, मङ्गलार्थम् इति। सिद्धशब्दम् आदितः प्रयुङ्क्ते, मङ्गलादीनि हि शास्त्राणि प्रथन्ते, वीरपुरुषाणि च भवन्ति, आयुष्मत्पुरुषाणि च अध्येतारश्च सिद्धार्थाः यथा स्युः इति। एवं च मङ्गलार्थं वार्तिककृता सिद्धशब्दः आदौ प्रयुक्तः, अगर्हित अभीष्टार्थसिद्धिरेव मङ्गलमित्यभिधीयते। एवं च सिद्धशब्दस्य प्रयोजनद्वयं मङ्गलार्थं च प्रयुज्यते इति मङ्गलार्थबोधनाय च अत्र सिद्धशब्दः आदौ प्रयुक्तः इत्यवगम्यते। किञ्च नित्यशब्दप्रयोगेपि संशयः भवत्येव। यथा सिद्धशब्दः नित्यपर्यायः कार्यपर्यायश्च वर्तते, तद्वत् नित्यशब्दोऽपि कार्यप्रतिद्वन्द्व्यर्थकः तथा आभीक्ष्ण्यार्थकश्च। तर्हि नित्यशब्दे प्रयुक्तेपि संशयः स्यादेव, तस्यापि द्व्यर्थकत्वात् नित्यशब्दस्यापि द्व्यर्थकत्वात् नित्यशब्दे प्रयुक्तेपि संशयो भवति, किमयम् अत्र प्रयुक्तः नित्यशब्दः कार्यविपरीतार्थबोधकः उत आभीक्ष्ण्यार्थबोधकः इति। यतः नित्यशब्दः आभीक्ष्ण्यार्थेपि वर्तते, तद्यथा नित्यप्रहसितः नित्यप्रजल्पितः इति। अर्थात् अयं नित्यम् आभीक्ष्णेन असकृत् हसति असकृत् जल्पति इत्यर्थे नित्यशब्दः प्रयुज्यते। अतः नित्यशब्दे प्रयुक्तेपि अत्र संशयः जायते एव। तर्हि नित्यशब्दे प्रयुक्ते अत्र नित्यशब्दः कार्यविपरीतार्थबोधकः इत्यत्र व्यवस्थापनार्थं व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति न्यायेन अयं संशयः वारणीयः भवेत्। तर्हि तेनैव प्रकारेण सिद्धशब्दमेव आदौ प्रयुज्य व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति न्यायेन तस्य नित्यार्थकत्वं व्यवस्थापयितुं शक्यते। अपि च तस्य मङ्गलार्थत्वं च आदौ प्रयोगः वर्तते इति तस्य इतोपि एकं प्रयोजनम् अधिकं लब्धं। मङ्गलार्थं च सिद्धशब्दः आदौ प्रयुक्तो वर्तते इति। ततः परम् एतावता सिद्धशब्दस्य नित्यपर्यायवाचित्वं व्यवस्थापितं। तदुत्तरम् अत्र वार्तिके यः अर्थशब्दः श्रूयते तस्य अर्थशब्दस्य अर्थः कः? जातिर्वा व्यक्तिर्वा इति। यतः
अत्र कः विग्रहः आश्रितः शब्दार्थसम्बन्धे इत्यत्र द्वन्द्वसमासः आश्रितः। शब्दश्च अर्थश्च सम्बन्धश्च एतेषां समाहारः शब्दार्थसम्बन्धं तस्मिन् शब्दार्थसम्बन्धे इति। तर्हि अत्र त्रयाणामपि नित्यत्वं लब्धं। शब्दः सिद्धः, अर्थः सिद्धः, सम्बन्धश्च सिद्धः इति अयमर्थः लभ्यते। यदि वयम् अर्थशब्देन जाते ग्रहणे अयं विग्रहः युज्यते उत व्यक्तेर्ग्रहणे अयं विग्रहः युज्यते इति आलोचयामश्चेत् जातिग्रहणे सत्येव अर्थः इति शब्देन जातिः यदा गृह्यते तदानीमेव अयं विग्रहः अत्र युक्तो भवति। यतः जातिः नित्या, द्रव्यं तावत् व्यक्तिस्तावत् अनित्या भवति, द्रव्यम् अनित्यं भवति। अतः अत्र अर्थशब्देन जातेर्ग्रहणे एव एतादृशविग्रहः अत्र सम्भवति। अर्थात् द्वन्द्वसमासं कृत्वा त्रयाणामपि द्वन्द्वसमासं कृत्वा शब्दशब्दस्य अर्थशब्दस्य सम्बन्धशब्दस्य च द्वन्द्वसमासं कृत्वा सिद्धे इति शब्देन अन्वये कृते सति त्रयाणामपि नित्यत्वम् इत्यर्थः सिद्ध्यति। तदेव भाष्यकारेण अत्र प्रश्नः चोदितः, तस्य समाधानं च उक्तम्। अथ कं पुनः पदार्थं मत्वा एष विग्रहः क्रियते सिद्धे शब्दे अर्थे सम्बन्धे च इति आकृतिमित्याह। आकृतिः पदार्थः इति स्वीकृत्य अर्थात् जातिः पदार्थः इति स्वीकृत्य अयं विग्रहः कृतः, तदानीमेव अयं विग्रहः अपि युज्यते। अन्यथा एतादृशविग्रहकथनम् असङ्गतं स्यात्। यदि एतावता अर्थशब्देन जातिः स्वीकर्तव्या इति उक्तं तदानीमेव तत्र द्वन्द्वसमासस्य सार्थक्यं त्रिभिः शब्दैः सह त्रयाणां शब्दानाम् अपि द्वन्द्वसमासः तत्र युज्यते। ततः परं यदि अर्थशब्देन यदि वयं द्रव्यं स्वीकुर्मः तर्हि अत्र विग्रहः नोपपद्येत। तर्हि कीदृशविग्रहः कार्यः तदानीम् इति प्रश्ने यदि अर्थशब्देन द्रव्यं गृह्यते तर्हि सिद्धे शब्दार्थसम्बन्धे इत्यत्र शब्दश्च अर्थश्च सम्बन्धश्च इति द्वन्द्वः नोपपद्यते। अतः तत्र शब्दार्थसम्बन्धे इत्यत्र विग्रहः परिवर्तनीयः भवति। शब्दे अर्थसम्बन्धे च सिद्धे इति विग्रहः कार्यः। शब्दश्च अर्थसम्बन्धश्च अनयोः समाहारद्वन्द्वः शब्दार्थसम्बन्धं तस्मिन् शब्दार्थसम्बन्धे इति। तर्हि अर्थसम्बन्धशब्दस्य शब्दशब्दस्य च द्वन्द्वसमासः क्रियते, शब्दश्च अर्थसम्बद्धश्च इति। तर्हि अत्र अर्थशब्दः सम्बन्धे इत्यस्य विशेषणं भवति। अर्थेन सह सम्बन्धः अर्थसम्बन्धः, तर्हि अत्र अर्थशब्दः सम्बन्धविशेषणं भवति। एवञ्च अर्थस्य द्रव्यस्य अनित्यत्वेपि अर्थवतां शब्दानां द्रव्याणां तद्बोधकशब्दैः सह यः सम्बन्धः सः तावत् सर्वदा नित्यो भवति। अतः शब्दश्च अर्थसम्बन्धश्च शब्दार्थ अनयोर्द्वन्द्वः शब्दार्थसम्बन्धं तस्मिन् शब्दार्थसम्बन्धे इति विग्रहः कार्यः। तदेव अत्र भाष्यकारेण उक्तम्। अथ द्रव्ये पदार्थे कथं विग्रहः कर्तव्यः सिद्धे शब्दे अर्थसम्बन्धे च नित्यो ह्यर्थवताम् अर्थैः अभिसम्बन्धः इति। ततः परम् अत्र पुनः अर्थशब्देन द्रव्यस्य ग्रहणेपि अत्र शब्दे अर्थे सम्बन्धे च सिद्धे इति विग्रहः कर्तुं शक्यते इति व्यवस्थापयति अत्र भाष्यकारः। द्रव्यस्यापि नित्यत्वं साधयति, अत्र आकृतेः अनित्यत्वं साधयति। अर्थशब्देन द्रव्यग्रहणेपि शब्दार्थसम्बन्धे इत्यत्र द्वन्द्वः त्रयाणां शब्दानां द्वन्द्वः उपपद्यते एव। तदानीमपि शब्दे अर्थे सम्बन्धे च सिद्धे इति विग्रहः उपपद्यते। यतः द्रव्यमपि नित्यमेव, द्रव्यं हि नित्यम्, आकृतिः हि अनित्या। तत्कथं तदेव उक्तं भाष्ये। अथवा द्रव्ये एव पदार्थे एष विग्रहो न्यायः सिद्धे शब्दे अर्थे सम्बन्धे च इति। द्रव्यं हि नित्यम्, आकृतिः हि अनित्या। कथं न्यायते द्रव्यं हि नित्यम् आकृतिः अनित्या इति? एवं हि दृश्यते लोके मृत् कयाचिद् आकृत्या युक्ता पिण्डो भवति, पिण्डाकृतिम् उपमृद्य घटिका क्रियन्ते, घटिकाकृतिम् उपमृद्य कुण्डिका क्रियन्ते। एवमेव तथा सुवर्णं कयाचिदाकृत्या युक्तं पिण्डं भवति, पिण्डाकृतिम् उपमृद्य रुचका क्रियन्ते, रुचकाकृतिम् उपमृद्य कटकाः क्रियन्ते, कटकाकृतिम् उपमृद्य स्वस्तिका क्रियन्ते। पुनरावृत्तः सुवर्णपिण्डः पुनरपरया आकृत्या युक्तः कदिराङ्गसवर्णे कुण्डले भवतः आकृतिर् अन्या च भवति, द्रव्यं पुनस्तदेव। यथा अत्र उदाहरणे उक्तवत् सुवर्णं वर्तते, सुवर्णं कदाचित् कुण्डलाकारेण वर्तते, कदाचित् रुचकाकारेण वर्तते, कदाचित् स्वस्तिकाकारेण
वर्तते, अर्थात् सुवर्णः विकारं प्राप्नोति रुचकाकारेण। रुचकाकारं तत् सुवर्णम् उपमृद्य पुनः तदेव सुवर्णं कटकाकारेण क्रियन्ते, पुनः तमेव कटकम् उपमृद्य पुनः स्वस्तिकाकारेण तस्य सुवर्णस्य परिणामो भवति। तर्हि अत्र सुवर्णरूपद्रव्यं तु तदेव वर्तते, सुवर्णस्य आकृतिरेव पुनः पुनः भिद्यते परिवर्तते च। अतः एवमेव मृद्घटोदाहरणेपि अत्र मृत् घटाकारेण परिणमते, पुनः सः यदा घटः नष्टो भवति मृदाकारेण परिणमते, घटनाशोत्तरं सैव मृत् पुनः कुण्डिकाकारं प्राप्नोति। एवं रीत्या अत्र मृत् द्रव्यं तदेव वर्तते, मृदः आकार एव परिवर्तते। तर्हि आभ्याम् उदाहरणाभ्याम् अयं विषयः प्रतीयते, द्रव्यं हि नित्यम् आकृतिर्हि अनित्या इति। अतः अत्र सिद्धार्थसम्बन्धे इत्यत्र अर्थशब्देन द्रव्यस्य ग्रहणेपि सिद्धार्थसम्बन्धशब्दानां त्रयाणामपि शब्दानां द्वन्द्वः उपपद्यते एव। शब्दश्च अर्थश्च सम्बन्धश्च एतेषां द्वन्द्वः शब्दार्थसम्बन्धं तस्मिन् शब्दार्थसम्बन्धे इति त्रयाणां शब्दानामपि द्वन्द्वः उपपद्यते। ततः परम् एतावता द्रव्यस्य नित्यत्वम् आकृतेश्च अनित्यत्वं प्रसारितं। पुनः आकृतेश्च नित्यत्वं साधयति अत्र भाष्यकारः। आकृतावपि पदार्थे एष विग्रहः न्याय्यः सिद्धे शब्दे अर्थसम्बन्धे च इति। ननु चोक्तम् आकृतिरनित्या। पूर्वं तत्र मृद्घटोदाहरणेन सुवर्णकुण्डिका रुचकोदाहरणेन च आकृत्या अनित्यत्वं व्यवस्थापितम् इति चेत् तस्य समाधानमुच्यते। नित्या आकृतिः कथं न क्वचित् उपरता इति कृत्वा सर्वत्रोपरता भवति। इदानीं मृत् घटाकारेण परिणमते, तदानीं तस्य घटनाशेपि सा आकृतिः अन्यस्मिन् घटे उपलभ्यते एव। अतः आकृतिस्तावत् नित्या भवति। एकत्र उपरता एकत्र नष्टा चेत् सा आकृतिः अन्यत्र तु उपलभ्यते एव, अतः आकृतिरपि नित्या एव। एवं च अत्र अर्थशब्देन द्रव्यस्य वा ग्रहणं भवतु आकृतेर्वा ग्रहणं भवतु उभयोरपि नित्यत्वं वर्तते एव। उभयोरपि नित्यत्वे शब्दार्थसम्बन्धे इत्यत्र त्रयाणामपि शब्दानां द्वन्द्वः उपपद्यते। शब्दश्च अर्थश्च सम्बन्धश्च एतेषां द्वन्द्वः शब्दार्थसम्बन्धं तस्मिन् शब्दार्थसम्बन्धे शब्दार्थसम्बन्धे सिद्धे नित्ये सति इत्यर्थः लब्धः। एवं शब्दः अर्थः तयोश्च सम्बन्धः नित्यः इत्युक्तं। कथं ज्ञायते शब्दार्थसम्बन्धो नित्यः इति? शब्दः अर्थः सम्बन्धश्च तयोः सम्बन्धश्च नित्यः इति कथं ज्ञायते? तस्य समाधानत्वेन वार्तिकमिदम् अवततार वार्तिककृत् लोकतः। पूर्वमेव मया उक्तम्, इदं तावत् बृहत् वार्तिकमिदं सिद्धे शब्दार्थसम्बन्धे लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति। तर्हि अत्र लोकतः इति पदं सकृदेव प्रयुक्तं वर्तते अस्मिन् वार्तिके, तथापि तद्लोकतः इति पदम् अस्य वार्तिकस्य पूर्वखण्डेपि सम्बध्यते उत्तरखण्डेपि सम्बध्यते। अर्थात् अस्य वार्तिकस्य चतुर्भिः खण्डैः व्याख्या कृता। सिद्धे शब्दार्थसम्बन्धे इति प्रथमः खण्डः, लोकतः इति द्वितीयः खण्डः, अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति तृतीयः खण्डः, यथा लौकिकवैदिकेषु इति चतुर्थः खण्डः। तर्हि लोकतः इति पदं पूर्वखण्डे सिद्धार्थसम्बन्धे इत्यत्रापि सम्बध्यते, अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इत्यत्रापि सम्बध्यते। एवं च शब्दस्य अर्थस्य तथा सम्बन्धस्य च नित्यत्वे सिद्धे तस्य नित्यत्वं कथं सिद्धम् इति प्रश्ने तत्र वार्तिकस्य यः उत्तरभागः वर्तते लोकतः इति, सः अंशः अस्य समाधानत्वेन अत्र वार्तिककृता उक्तं लोकतः। लोकात् वयं ज्ञातुं शक्नुमः शब्दः अर्थः तयोश्च सम्बन्धः नित्यः इति। तस्य उदाहरणम् उक्तं भाष्यकृता। यथा कश्चन कुम्भकारकुलं गत्वा घटं कृत्वा मह्यं देहि, तं घटं स्वीकृत्य अहं कार्याणि करोमि, जलमाहरामि इति यथा इति कारणमुद्दिश्य इति प्रयोजनमुद्दिश्य यथा कुम्भकारकुलं गत्वा घटं कृत्वा मह्यं देहि इति वदति, तथा कश्चन पुरुषः लोके प्रयोगाय भाषणाय शब्दम् अपेक्षमाणस्सन् वैयाकरणकुलं गत्वा शब्दं कृत्वा मह्यं देहि अहं प्रयोक्तुं वाञ्छामि इति न कथयति। यतः सः लोकादेव लोके व्यवहारादेव शब्दम् अर्थं तयोश्च सम्बन्धं च सः परिचिनोति, जानाति। अतः लोकादेव वयं ज्ञातुं शक्नुमः
तत्र शब्दः अर्थः तयोश्च सम्बन्धः नित्यः इति तदेव उक्तम् अत्र भाष्ये यन्लोके अर्थमर्थमुपादाय शब्दान् प्रयुञ्जते नैषान् निर्वृत्तौ यत्नं कुर्वन्ति लोके तावत् अर्थबोधनाय शब्दानां प्रयोगः क्रियते तर्हि ये पुनः कार्याः भावाः निर्वृत्तौ तावत् तेषां यत्नः क्रियते तद्यथा घटेन कार्यं करिष्यन् कुम्भकारकुलं गत्वा आह कुरु घटं कार्यमनेन करिष्यामि इति कश्चन कथयति तथा न तद्वत् शब्दान् प्रयुक्ष्यमाणः वैयाकरणकुलं गत्वा कुरु शब्दान् अहं प्रयोक्ष्ये इति न कथयति यतः सः लोकादेव शब्दम् अर्थं तयोश्च सम्बन्धं जानाति इति तात्पर्यम् अतः लोकादेव शब्दः अर्थः तयोश्च सम्बन्धः नित्यः इति अवगम्यते ततः परम् एतावता वार्तिकस्य द्वितीयः खण्डः व्याख्यातः ततः परं तृतीयः खण्डः लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति पूर्वमेव उक्तं तत् पुनः कथयामि तत्र लोकतः इति पदं वार्तिकस्य उत्तरखण्डे तृतीयखण्डेपि सम्बध्यते इति अतः लोकतः इति पदं पुनः अत्र सम्बध्यते लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति तत्र अयं वार्तिकखण्डः पुनः किमर्थम् अवतरितः इति चेत् शब्दार्थसम्बन्धानां लोकत एव सिद्धत्वात् लोके एव शब्दार्थसम्बन्धेषु प्रमाणभूतः वर्तते लोक एव शब्दार्थसम्बन्धेषु प्रमाणभूतः वर्तते इत्यतः लोकादेव शब्दः शब्दज्ञानम् अर्थज्ञानं तयोश्च सम्बन्धज्ञानं च भवति अतः शब्दानुशासनस्य अस्य व्याकरणस्य किं प्रयोजनमिति प्रश्ने तस्य समाधानत्वेन वार्तिकस्य अस्य अवतरणं वर्तते अत्र वार्तिके सकृदेव प्रयुक्तः लोकतः इति शब्दः तथापि स च शब्दः सिद्धे शब्दार्थसम्बन्धे इति वार्तिकस्य पूर्वखण्डे तथा अर्थप्रयुक्ते शास्त्रेण धर्मनियमः इति उत्तरखण्डे च सम्बध्यते अत्र भाष्यकारेण सिद्धे शब्दार्थसम्बन्धे इत्यत्र अन्वितस्य लोकतः इत्यस्य सम्भवन्तीम् एकवाक्यताम् अपि अनाश्रित्य लोकतः इत्यस्य पुनः अर्थप्रयुक्ते शास्त्रेण धर्मनियमः इत्यत्र अन्वयः कृतः किमर्थमिति चेत् न्यूनतापरिहाराय भाष्यकारेण अयं मार्गः आधृतः वर्तते लोकतः इत्यस्य लोकव्यवहारतः इत्यर्थः न केवलं लोकादिति न लोकव्यवहारात् इति अर्थः ग्राह्यः लोकतः नाम लोकव्यवहारत एव शब्दार्थसम्बन्धे सिद्धे अर्थज्ञानप्रयोजनकृते शब्दप्रयोगे अर्थप्रयुक्ते नाम अर्थे प्रयुक्तः अर्थप्रयुक्तः तस्मिन् अर्थप्रयुक्ते अर्थात् अर्थज्ञानप्रयोजनकृतं शब्दस्य प्रयोगः किमर्थं क्रियते अर्थज्ञानं भवतु इति तर्हि अर्थज्ञानं प्रयोजनं भवति शब्दप्रयोगस्य तर्हि अर्थज्ञानप्रयोजनाय कृते शब्दप्रयोगे शास्त्रेण धर्मनियमः क्रियते कः धर्मनियमः गवादय एव प्रयुक्ताः धर्मजनकाः न तु गाव्यादयः इत्येवं धर्मनियमः क्रियते इति अत्र एकवाक्यता बोध्या एवं च वार्तिकान्तर्गतस्य लोकतः इत्यस्य आवृत्त्या तस्य च अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इत्यत्र अन्वयो भवति अर्थे प्रयुक्तः अर्थप्रयुक्तः तस्मिन् अर्थप्रयुक्ते अर्थज्ञानप्रयोजनेन कृते शब्दप्रयोगे इति तदर्थः परस्य विशिष्टार्थाव अवबोधो भवतु इति शब्दः प्रयुज्यते प्रयोगेन आविर्भूतशब्दज्ञानेन अर्थज्ञानं जायते अतः अर्थज्ञानप्रयोजनेन प्रयुक्ते शब्दप्रयोगे धर्मनियमः क्रियते अर्थज्ञानप्रयोजनेन प्राप्तशब्दप्रयोगे शास्त्रेण अस्य इयं प्रकृतिः अस्य शब्दस्य अयं प्रत्ययः इत्यादि प्रकृतिप्रत्ययविभागज्ञानद्वारा गवादय एव प्रयुक्ताः शब्दाः धर्मजनकाः अर्थात् अर्थज्ञानप्रयोजनाय शब्दः प्रयुज्यते तस्मिन् शब्दे इयं प्रकृतिः अयं प्रत्ययः इति प्रकृतिप्रत्ययविभागज्ञानपूर्वकं यः प्रयुङ्क्ते स एव धर्मभाग् भवति तादृशप्रयुक्तः शब्द एव एवं रीत्या प्रयुक्तः शब्द एव धर्मजनको भवति इति शास्त्रेण धर्मनियमः क्रियते अत्र धर्मनियमः इत्यत्र कः विग्रहः इति विषयमधिकृत्य इदानीं प्रतिपाद्यते धर्मनियमः इत्यस्य त्रिधा व्युत्पत्तिः प्रदर्शिता भाष्ये धर्माय नियमः धर्मनियमः धर्मार्थो नियमः धर्मनियमः धर्मप्रयोजनो नियमः धर्मनियमः इति त्रिधा विग्रहः अत्र क्रियते तत्र प्रथमायां व्युत्पत्तौ धर्मशब्दस्य प्रत्यवायपरिहारः इत्यर्थः अर्थात् धर्माय नियमः धर्मनियमः इत्यत्र धर्मशब्दस्य प्रत्यवायपरिहारः इत्यर्थः अर्थात्
प्रत्यवायपरिहाराय नियमः इति तात्पर्यम्। एकस्य विधेः तद् इतरनिषेधफलकत्वं सुप्रसिद्धं। यथा एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति श्रुतिवाक्यं वर्तते। इदं श्रुतिवाक्यं किं कथयति? साधुशब्दप्रयोगे सति सः पुरुषः यः साधुशब्दं प्रयुङ्क्ते सः स्वर्गे लोके कामधुग् भवति इति कथयति। तर्हि साधुशब्दप्रयोगे तत्र पुण्यं फलं लभ्यते इति प्रतिपादयति इदं वाक्यं। तेन तद् विपरीतार्थप्रतीतिरपि भवति, अर्थात् असाधुशब्दप्रयोगे पापं च भवति, स तावत् पुरुषः स्वर्गलोकं न याति इत्यर्थोपि एतत् श्रुतिवाक्यप्रतिपाद्य अर्थविपरीतार्थोपि अस्माद् वाक्यात् प्रतीयते इत्यवगन्तव्यम्। तथा च प्रत्यवायपरिहाराय क्रियमाणः नियमः धर्मनियमः इत्यर्थः। तर्हि शास्त्रेण प्रत्यवायपरिहाराय नियमः क्रियते इत्यर्थः लभ्यते। अत्र धर्माय नियमः इत्यत्र चतुर्थी तु प्रयुक्ता वर्तते, परन्तु प्रकृतिविकृतिभावे एव चतुर्थ्या विधानात् अत्र प्रकृतिविकृतिभावरूपार्थस्य असत्वात् अत्र तस्मिन् अर्थे चतुर्थी इति वक्तुं न शक्यते। नापि अत्र समासश्च सम्भवति। चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः इति सूत्रेण प्रकृतिविकृतिभावार्थेव चतुर्थ्यन्तस्य समासविधानात्। अतः अत्र सुप्सुपा इति समासो बोध्यः अथवा षष्ट्यन्तेन समासः ग्राह्यः। एवं च अत्र प्रत्यवायपरिहाराय यः नियमः क्रियते सः धर्मनियमः शास्त्रेण क्रियते इति एकः अर्थः लब्धः प्रथमायां व्युत्पत्तौ। अतः द्वितीया व्युत्पत्तिः धर्मनियमः इत्यत्र द्वितीया व्युत्पत्तिर्भवति धर्मार्थो नियमः धर्मनियमः इति। नियमस्य धर्मार्थत्वात् नियमोऽपि अत्र धर्मशब्देन अभिधीयते। अत्र उत्तरपदलोपि कर्मधारयः ग्राह्यः। अत्र धर्मार्थो नियमः इत्यनेन साधुभिर्भाषितव्यमिति नियमवाक्यं ग्राह्यम्। तेन वाक्येन साधुभिरेव अर्थः प्रत्येतव्यः इति नियमः क्रियते। स एव नियमः अत्र धर्मशब्देन गृह्यते। तथा च साधुशब्दैः अर्थे बोधिते सति धर्मः जायते। तथा च अत्र द्वितीयपक्षे धर्मनियमः इत्यस्य धर्मफलकः नियमः इत्यर्थः सम्पद्यते। अथ तृतीया व्युत्पत्तिः। तृतीयस्यां व्युत्पत्तौ धर्मशब्दस्य अपूर्वम् इत्यर्थः। अपूर्वं नाम पुण्यम् इति। अत्र धर्मनियमः इत्यस्य धर्मप्रयोजनः नियमः इत्यर्थः प्रोक्तः। अत्र प्रयोजनशब्दः कर्मल्युडन्तः। धर्मस्य प्रयोजनः धर्मप्रयोजनः इति षष्ठीसमासः अत्र ग्राह्यः। साधुभिर्भाषितव्यम् इति नियमवाक्यम् अत्र उदाहरणत्वेन ग्राह्यम्। इदं वचनं श्रुत्वा पुरुषः साधुशब्दप्रयोगे प्रवृत्तो भवति, येन सः पुण्यभाग् भवति। तस्य प्रवृत्तेः कारणं तत्र लिङ्गादिश्रवणमेव। तथा च धर्मस्य अपूर्वस्य अर्थात् पुण्यस्य प्रयोजनः अर्थात् प्रयोज्यः नियमः प्रवर्तकः नियमः इत्यर्थः। स एव अत्र धर्मनियमशब्देन उच्यते। अर्थात् पुण्याय यः नियमः प्रवर्तयति तादृशनियमः धर्मनियमः इति शब्देन अत्र ग्राह्यः। तर्हि साधुभिर्भाषितव्यम् इति इदं नियमवाक्यं यद्वर्तते इदमपि अस्य उदाहरणं भवति। एतादृश तृतीयव्युत्पत्त्यर्थेपि इदं वाक्यम् उदाहरणं भवति। तथा च त्रिधा व्युत्पत्तिः अत्र धर्मनियमः इत्यत्र प्रदर्शिता। तथा च प्रत्यवायपरिहाराय क्रियमाणः नियमः पुण्याय क्रियमाणः नियमः यथा लोके वेदे च क्रियते तथा व्याकरणेनापि प्रत्यवायपरिहाराय पुण्याय च नियमः क्रियते इति तात्पर्यम्। ततः परं वार्तिकस्य चतुर्थः खण्डः वर्तते यथा लौकिकवैदिकेषु इति। इतः परं वार्तिकस्य चतुर्थः खण्डः अत्र व्याख्यायते। वार्तिकस्य चतुर्थः खण्डः भवति यथा लौकिकवैदिकेषु इति। शास्त्रेण धर्मनियमः क्रियते इत्युक्तम्। एतादृशनियमः कुत्र दृष्टः इत्याशङ्कायाम् अयं वार्तिकांशः अवतारितः वार्तिककृता। लोकवेदयोः भवाः अवयवभूताः ये नियमाः ते च लोकवेदशब्देन अभिधातुं शक्यन्ते। तथापि तद्दितान्तः लौकिकवैदिकेषु इति शब्दः प्रयुक्तः। लोकवेदशब्दयोः समुदाये अवयवे च समाना एव प्रवृत्तिः। अवयवे समुदायशब्दप्रयोगदर्शनात् केवल लोकवेदशब्दोपादानेनैव तदवयवबोधसम्भवात् तद्दितान्तप्रयोगस्तु प्रियतद्दितत्वकारणेन। अर्थात् अत्र यथा लोके वेदे च इत्येव वक्तुं शक्यमासीत्। लौकिकशब्दः वैदिकशब्दः अत्र प्रयुक्तः वर्तते। लौकिकः नाम लोके भवः लौकिकः वेदे भवः वैदिकः। लौकिकः नियमः वैदिकः नियमः इति। लोके वेदे वर्तमानः नियमः इति लोकवेदशब्दप्रयोगेनैव तादृश अर्थः प्रतीयते। किमर्थं तर्हि तद्दितान्तप्रयुक्तः? तत्र तद्दितान्तेषु प्रीतिर्वर्तते इति कारणात्। तदेव अत्र भाष्यकृता च उक्तं प्रियतद्दिताः दाक्षिणात्याः इति। केचन प्रयोगं कुर्वन्ति वनस्पतयः इति केचन वदन्ति,
केचन तावत् वानस्पत्यमिति प्रयुङ्क्ते। अत्र तावत् स्वेच्छा एव तत्र नियोगस्य कारणं प्रयोगस्य कारणं भवति। एतदेव भाष्यकारेण उक्तं प्रियतद्धिताः दाक्षिणात्याः इति। यथा लोके वेदे चेति प्रयोक्तव्ये यथा लौकिकवैदिकेषु इति प्रयुञ्जते इति। अत्र वार्तिककाराः इति शेषः बोधनीयः अस्य वाक्यस्य, प्रियतद्धिताः दाक्षिणात्याः वार्तिककृतः इति। लौकिकवैदिकेषु इति प्रयोगमपि समर्थयति भाष्यकारः अत्र। लोके भवाः सिद्धान्ताः वेदे भवा सिद्धान्ताः लौकिकवैदिकसिद्धान्ताः, तेषु लौकिकवैदिकसिद्धान्तेषु इत्यर्थः अत्र ग्राह्यः। यथा लौकिकवैदिकेषु च सिद्धान्तेषु नियमः दृश्यते तद्वदेव शास्त्रेणापि नियमः क्रियते। लोके विद्यमानान् नियमान् उदाहरति। अभक्ष्यो ग्राम्यकुक्कुटः अभक्ष्यो ग्राम्यसूकरः इत्युच्यते। भक्ष्यं च नाम यत् क्षुत्प्रतिघातार्थम् उपादीयते तत्। श्वमांसादिरपि क्षुत्प्रतिहन्तुं शक्यं। क्षुन्निवृत्तिः श्वमांसादिभिरपि संभवति। तत्र नियमः क्रियते इदं भक्ष्यम् इदम् अभक्ष्यम् इति। एवं खेदात् स्त्रीषु प्रवृत्तिर्भवति। समानश्च खेदविगमः गम्यायां च अगम्यायां। यदा दुःखं जायते तदानीं स्त्रीषु प्रवृत्तिर्भवति। तर्हि दुःखनिवृत्तिः यस्यां कस्याञ्चित् वा प्रवृत्तौ अपि दुःखनिवृत्तिर्भवति। तथापि शास्त्रेण धर्मनियमः क्रियते इयं गम्या इयम् अगम्या इति। वेदेऽपि नियमाः वर्तन्ते तदुदाहरति अत्र। पयोव्रतो ब्राह्मणः यवागुव्रतः राजन्यः आमीक्षाव्रतो वैश्यः इत्युच्यते। शालिमांसादीनपि व्रतयितुं शक्यं। तत्र नियमः क्रियते ब्राह्मणः पयोव्रतो भवेत्, राजन्यः यवागुव्रतो भवेत्, वैश्यः आमीक्षाव्रतो भवेत् इति। तर्हि वेदेपि एवं नियमः क्रियते। एवं व्याकरणेनापि नियमः क्रियते। समानायामर्थावगतौ शब्देन अपशब्देन च धर्मनियमः क्रियते। शब्देनैव अर्थः बोधनीयः नापशब्देन। एवं क्रियमाणम् अभ्युदयकारी भवति। एवं यः नियमान् परिपालयति सः अभ्युदयं महत् श्रेयः प्राप्नोति इति। एतदेव भाष्ये उक्तम्। एवम् इहापि समानायामर्थावगतौ शब्देनापशब्देन च धर्मनियमः क्रियते इति। शब्देनैव अर्थः अभिधेयः नापशब्देन। एवं क्रियमाणम् अभ्युदयकारी भवति इति। समानायाम् इति कथनेन अत्र भाष्यवचनं वर्तते समानायाम् अर्थावगतौ शब्देनापशब्देन च इति। तर्हि समानायाम् इति कथनेन अपभ्रंशेषु च शक्तिरस्ति इति बोध्यते। केचन अपभ्रंशेषु शक्तिर्नास्ति अपभ्रंशश्रवणोत्तरं साधुस्मरणेन अर्थप्रतीतिः भवति इति अभिप्रयन्ति। अतः अपभ्रंशेषु शक्तिभ्रमः वर्तते इति तेषाम् अभिप्रायः। शक्तिभ्रमश्च इत्थं केनचित् गावी इति प्रयुक्ते गौः इति साधुस्मरणात् प्रयोज्यस्य बोधेऽपि तटस्थस्य पुरुषस्य गावी शब्दादेव अस्य गोबोधः इति तटस्थस्य अपभ्रंशे शक्तिभ्रमः इति तन्मूलक एव भ्रमः एव अन्येषामपि इति। तन्न वस्तुतः विनिगमनाविरहात् अपभ्रंशेष्वपि शक्तिरस्त्येव। अपभ्रंशश्रवणोत्तरमपि अविलम्बेन बोधोदयात्। एवं च यदि साधुस्मरणोत्तरमेव बोधो जायते चेत् तर्हि बोधे विलम्बः स्यात्, परन्तु बोधे विलम्बं न पश्यामः। अतः अविलम्बेन बोधोदयात् अपभ्रंशेष्वपि शक्तिरस्त्येव। एवं च समानायाम् अर्थप्रतीतौ साधुभिरेव अर्थः प्रत्येतव्यः न तु अपशब्दैः। तत्र के साधवः इति प्रश्ने समुत्पन्ने व्याकरणेन निष्पादनात् तद्वारा शास्त्रेण धर्मः विधीयते इति बोध्यम्। एतत् शास्त्रनिष्पन्नाः शब्दाः साधवः, अन्ये असाधवः इति तैरेव साधुशब्दैः अर्थः बोधनीयः इति शास्त्रेण धर्मनियमः क्रियते। एतावता अत्र धर्मनियमाधिकरणम् अधिकृत्य प्रतिपादितम्। एवं च सिद्धे शब्दार्थसम्बन्धे लोकतो अर्थप्रयुक्ते शास्त्रेण धर्मनियमः इति इदं वार्तिकं चतुर्धा विभज्य चतुर्णामपि भागानाम् अत्र व्याख्या प्रस्तुता। धन्यवादः।